जीवनं कुर्वन्तः सन्ति। एकस्मिन् सर्वकारीय विद्यालये आचार्यरूपेण संस्कृतं पाठयन्तः सन्ति। निरन्तरं संस्कृतकार्ये आत्मानं योजयित्वा बहुषु वर्षेषु संस्कृतकार्यस्य उत्कलराज्ये विकासनिमित्तं कार्यकर्तॄणां प्रेरणास्रोतरूपेण स्वयं सरल मृदु भाषया व्यवहारं कुर्वन्तः अस्माकं सर्वेषां परिचिताः सन्ति। अद्य विशेषेण ते निमन्त्रिताः। अस्य वर्गस्य शुभवचनानि उक्त्वा शुभारम्भं कुर्वन्तु इति अस्माकम् आग्रहं स्वीकृत्य ते अस्मासु इदानीं सन्ति। अहं तान् सादरं प्रार्थये कृपया एतस्य वर्गस्य उद्घाटनस्य भाषणं कुर्वन्तु इति श्रीमन्तः नरसिंहचरण पंडा महोदयाः। पंडा महोदयः स्वीयं स्पीकर स्पर्शं कृत्वा ऑन कुर्वन्तु। भवतां ध्वनिः न आयाति। मोबाइल यन्त्रस्य जवनिका स्पर्शः यदा क्रियते तत्र माइक एवं वीडियो चित्रद्वयमस्ति। माइक चित्रम् इदानीं रक्तवर्णीयं स्यात्। तस्य एकवारं स्पर्शः क्रियते चेत् तद् सक्रियं भवति। तदा एव ध्वनिः आगन्तुं शक्नोति, वयं श्रोतुं शक्नुमः। एकवारं हिमालयः किरीटिनीं ब्रह्मराजर्षि रत्नाढ्यां वन्दे भारतमातरम्। सर्वेषां कृते नमस्कारः। समग्र विश्वे करोनाख्या महामारी ताण्डवं रचयति। इदानीं सर्वे भीताः किं कर्तव्य विमूढाः भवन्ति। अस्मिन् समये जनमानसे पुनः आशां प्रेरणां च सञ्चारयितुं संस्कृतभारती विविधान् कार्यक्रमान् प्रस्तौति। शास्त्रपरिचयवर्गाः तेषु अन्यतमाः। योगादि चतुर्विषयेषु शास्त्रपरिचयं समाप्य अद्यारभ्य पंचमस्थाने वेदान्तसारः उपनिषत् च इति विषये अपराह्न 4:00 5:00 यावत् शास्त्रचर्चा भविष्यति। विश्वज्ञान भाण्डागारस्य कुञ्चिका वेदान्तादि शास्त्रेषु विद्यते। न केवलं ज्ञानं विज्ञानं प्रज्ञानं च। प्रज्ञानं नाम ब्रह्म इति। एतेषाम् अनुभवः वेदान्तादि शास्त्राध्ययनद्वारा सम्भवति। संस्कृतभारती सम्भाषणतः शास्त्राध्ययनं यावत् जनानां मनसि श्रद्धाभावम् उत्पादयति। कथ्यते धर्मस्य तत्त्वं निहितं गुहायाम्। शास्त्ररूप गोपनीय स्थाने धर्मस्य तत्त्वं निहितम् अस्ति। अतः सरल रूपेण वेदादि शास्त्राणि प्रति जनान् आकर्षयितुं महान् शास्त्रज्ञः युवकः कुशल संघटकः डॉक्टर श्रीराम महोदयः वेदान्तादि शास्त्राणां सरल व्याख्यानं प्रदास्यति। अद्यारभ्य डॉक्टर श्रीराम महोदय संस्कृत भारत्याः दक्षिण क्षेत्रस्य क्षेत्र संगठन मंत्री विद्यते। कठिन शास्त्राणि सरल रूपेण स्वयं अध्ययनं कृत्वा उपस्थापयति च
महोदयाः महोदयस्य उपस्थापने बहु दक्षता विद्यते। इदं व्याख्यानम् अस्मान् शास्त्राध्ययनं प्रति प्रेरयिष्यति। महाविपत्तिः अचिरादेव विनश्यति। यत् जानीमः तत् अन्येषां कृते ज्ञापयाम इति अस्माकं पूर्वजाः वदन्ति। अतः अस्मिन् समये शास्त्रचर्चा प्रचलिष्यति। वयं सर्वे सादरं शास्त्रचर्चां शृण्मः। भारतीय शास्त्रज्ञानं समग्र विश्वे प्रसिद्धम् अस्ति। शास्त्रं विना समाजस्य उत्थानं न भविष्यति, विपत्तिः अपि न गमिष्यति। अतः वयं शास्त्रचर्चां श्रीराममहोदयस्य मुखतः सरलभाषया शृण्मः। सर्वे निरामयाः भवन्तु, विश्वस्य कल्याणम् अस्तु, शास्त्र परंपरा पुनः विलसतु इति विनिवेद्य विरमामि। जयतु संस्कृतं, जयतु भारतं। धन्यवादः। नमो नमः। बहु धन्यवादाः। नरसिंहचरण पंडा महोदयानां सारल्यं, तेषां भाषया अपि तेषाम् उद्घाटनस्य यत् शुभवचांसि तानि श्रुत्वा अपि अस्माकं मनसि एकं चित्रम् आगच्छति। कार्यकर्ता नाम सरलस्वभावः, भाषयापि सारल्यं परिलक्षितं भवति। अस्माकम् एकः ज्येष्ठकार्यकर्ता सर्वदा संस्कृतभारत्याः कार्यकर्तॄन् दृष्ट्वा सः वदति स्म, संजीव, विद्वान् इति पदस्य व्याख्या संस्कृतभारत्याः कार्यकर्तॄणां परिश्रमः, सक्रियता, तेषां श्रद्धा, एतत् सर्वं दृष्ट्वा एव सिद्धं भवति। यस्तु क्रियावान् स एव विद्वान्। यः क्रियावान् अस्ति स एव विद्वान् अस्ति। शास्त्राणि अधीत्य अपि सक्रियः नास्ति, एकस्मिन् कोणे उपविशति, शास्त्रेषु पारंगतः पाण्डित्यं सम्पाद्य अपि समाजाय तस्य वितरणं न करोति, तर्हि मम दृष्ट्या स तु विद्वान् नास्ति। परन्तु स्वल्पमपि अधीत्य समाजाय एतस्य कथम् उपयोगः स्यात्, प्रसारः स्यात्, एतादृशकार्ये संस्कृतभारत्याः सर्वेपि कार्यकर्तारः सक्रियाः दृश्यन्ते। अतः यः क्रियावान् अस्ति स एव विद्वान्। तादृशः अस्माकम् एकैकः कार्यकर्ता समग्र देशे विश्वे यावत् अधीतं तावदेव समाजाय दातुम् उद्युक्तः। तादृशेषु अन्यतमः अस्माकं श्रीराम महोदयः। यद्यपि परंपरया गुरुमुखात् व्याकरणशास्त्रम् अधीतं, परन्तु शास्त्रपरिचय वर्गे अग्रे वेदान्तस्य उपनिषदां परिचयः भवतु इति धिया तैः परिश्रम साध्यं यत् कार्यं, समग्र सिद्धता, एतादृशं यत्किमपि स्लैड् निर्माणं सर्वं विधाय अस्माकं कृते सुलभः भवेत् सः ग्रन्थः, तच्छास्त्रं, तन्निमित्तं सिद्धतां कृतवन्तः। ते 7 दिनानि अस्माकं कृते एतस्य शास्त्रस्य परिचयं कारयन्ति। तेषां स्वागतम्, अभिनन्दनम्। इतः परं श्रीराम महोदयाः वेदांत शास्त्रस्य परिचयं कारयिष्यन्ति। तेषाम् अभिनन्दनं, स्वागतम्। सर्वेभ्यो नमस्काराः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो नमो वंश ऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः। अत्र उपस्थितानां सर्वेषां ज्येष्ठानां सादरं प्रणामान् कृत्वा
ईदृशकार्यकर्तुः अपि एतादृशः कश्चन प्रयत्नः भवितुमर्हति इति विश्वस्य। एवं अखिल भारतीये शास्त्र परिचय वर्गे वेदांत शास्त्रस्य परिचयं कारयितुम् अवसरम् अनुमतिं दत्तवद्भ्यः सर्वेभ्योऽपि मदीयाः प्रणामाः। उपस्थितान् सर्वान् अभिवन्द्य अहं विषयप्रवेशं कर्तुमिच्छामि। वेदान्तशास्त्रस्य परिचयं वयं प्राप्नुमः। तत्र कश्चन शब्दः अस्ति, जीव ब्रह्म ऐक्यम् इति श्रूयते। तदा एकम् अन्यदपि अस्माकं स्मरणपथम् आरोहति, महावाक्यम् इति। महत् च तत् वाक्यं च महावाक्यम्। नामश्रवणे महद्वाक्यम् अति दीर्घं वाक्यं स्यात् इति भाति, परन्तु तत् केवलं पदत्रय घटितं वाक्यं भवति। तत् त्वम् असि, अहं ब्रह्म अस्मि, एतदपेक्षया अधिकानि पदानि कान्यपि तत्र न भवन्ति। एतावदल्पं वाक्यं कथं महावाक्यं भवति? नूनं तस्य प्रतिपाद्यः विषयः सः अस्ति महान्। महान् इत्युक्ते आपेक्षिकं महत्वं तत्र न विवक्षितं, किन्तु सर्वमहान्, सर्वेभ्यो महत्तरेभ्योऽपि महान्, अपरिच्छिन्नः इति शब्देन वक्तुं शक्यते। तादृशम् अर्थं बोधयति इत्यतः इदं वाक्यं महावाक्यम्। शास्त्रे जीव ब्रह्म अभेद बोधकं वाक्यं महावाक्यम् इति व्यवह्रियते। अस्तु, इदानीम् अनेन वाक्येन बोधनीयः अर्थः कः इति पश्यामः। सर्वासु उपनिषत्सु महावाक्यम् अस्माभिः उपलब्धुं शक्यते। ऋग्वेद ऐतरेय उपनिषदि प्रज्ञानं ब्रह्म, अथर्ववेद माण्डूक्योपनिषदि अयमात्मा ब्रह्म, सामवेद छान्दोग्योपनिषदि तत्त्वमसि, यजुर्वेद बृहदारण्यकोपनिषदि अहं ब्रह्मास्मि। परन्तु अति स्पष्टम् उदाहरणैः प्रदर्शयितुं अत्यन्तं प्रसिद्धं तत्त्वमसि इति वाक्यम् उदाहरणार्थं वयं स्वीकुर्मः। तत् त्वम् असि। पदत्रयम् अत्र विद्यते। प्रकाश्य अग्रे गच्छतु। त्वं पदार्थः जीवात्मा, कर्ता, भोक्ता, परलोकगामी, संसारी, यस्य संसारात् निवृत्त्यर्थं शास्त्रम् आरब्धव्यम्, सः एकः प्रसिद्धः महावाक्ये त्वं पदार्थः। प्रकाशी अग्रे गच्छतु। अस्मिन् महावाक्ये त्वम् इति शब्दः वर्तते। जीवपरः सः शब्दः, तस्मात् त्वं पदार्थः इति व्यवह्रियते। यदि अहं ब्रह्म अस्मि इति वाक्यं स्वीक्रियते, तदा अयम् अहं पदार्थः भविष्यति। अयमेव अहं पदार्थः भविष्यति।
तत्र तत् इति द्वितीयं पदम्। तत् पदम् ईश्वरं बोधयति। ईश्वरः कः? समस्तस्य जगतः मनसापि अचिन्त्य रचनारूपस्य भाष्यकारोक्त रचना विशेष विशिष्टस्य कारणभूतः ईश्वरः परमेश्वरः सर्वज्ञः सर्वशक्तिः। एवं तत् त्वम् इति पदद्वयं यदा पृथक् उपयुज्यते तदा एवं स्थितिः। तत् त्वम् असि इति वाक्यरूपेण यदा प्रयुज्यते तदा श्रोता कथम् अवगच्छति? तत्र काचित् समस्या अस्ति। अस्माकम् इच्छा अहं तदस्मि इति बोधं श्रोता प्राप्नुयात् इति, सः तद् बोधवान् स्यात्। श्रोता अहं तदस्मि इति बोधवान् स्यात्, किन्तु अहं तदस्मि इति बोधस्य प्रतिकूलः अनुभवः पूर्वं वर्तते चेत् तदानीं सः तं बोधं न स्वीकरोति। उदाहरणार्थं कोऽपि मां दृष्ट्वा चिन्तयतु, श्रीरामं दृष्ट्वा एषः वृत्त्या वैद्यः इति वदति चेत् अहम् आत्मानं तथा न भावयामि इत्यतः अहं न वैद्यः इति अहं न अङ्गीकरोमि। एवमेव तत्पदार्थस्य ईश्वरस्य स्वरूपं यथा वर्णितं, समस्तस्य जगतः स्रष्टा पालयिता संहारकः इति एतत् सर्वं श्रुत्वा यदि त्वं तदसि इत्युपदिश्यते तर्हि सः त्वं पदार्थस्य अर्थम् अहम् ईश्वरः इति अहं कथं चिन्तयेयम्? किं जगतः स्रष्टा अहं भवेयम्? किं मदधीना जगतः सृष्टिः? नैव, अहं न ईश्वरो भवामि। अतः अस्य वाक्यस्य अर्थबोधः मम न जायते। इदं प्रत्यक्षम्। किञ्चित् अस्माभिः आलोचनीयं, लोके यः ईश्वरं न जानाति सः अयम् ईश्वरः अयं न ईश्वरः इति विवेक्तुं न समर्थः। यतः अभावज्ञानं प्रति प्रतियोगिनः ज्ञानम् आवश्यकम्। उदाहरणार्थं घटः नास्ति इति ज्ञातुं प्रथमं घटस्य ज्ञानम् आवश्यकम्। घटाभावज्ञानार्थं घटस्य सत्ताज्ञानम् आवश्यकम्। अस्मिन् मेलने उदाहरणार्थम् अस्मिन् वर्गे शास्त्रपरिचयवर्गे सञ्जीव महोदयः अस्ति वा इत्युक्ते अहं यं कञ्चित् पृच्छामि। चिन्तयतु, सञ्जीव महोदयः अस्ति वा? यदि सः सञ्जीव महोदयस्य परिचेता भवति तर्हि यदि सः तं जानाति तर्हि सञ्जीव महोदयस्य सत्तां वा अविद्यमानत्वं वा सः वक्तुं शक्नोति। नो चेत् सः वक्तुं न शक्नोति। एवमेव कञ्चित् पुरुषम् अपरिचितं प्रदर्श्य एषः सञ्जीव महोदयः वा इति पृच्छामि चेदपि सः वक्तुं न शक्नुयात्। एवञ्च यदा अहम् ईश्वरः कः इति न जानामि तदा तस्यां दशायां त्वम् ईश्वरः इत्युक्ते अहम् ईश्वरः न इति बोधः न भवत्येव। परन्तु त्वम् ईश्वरः इत्युक्ते अहम् ईश्वरः इति बोधः आवश्यकः। तस्य प्रतिकूलः अनुभवः पूर्वमेव अस्य अस्ति इति कृत्वा एतदवश्यं वक्तव्यं भवति। तर्हि अदौ ईश्वरं कदा अजानात्? येन सह अहम् ईश्वरः न इत्यनुभवति? न पूर्वं कदापि। यत् स्वरूपं भवद्भिः निरूपितम् ईश्वरस्य यत् तटस्थलक्षणं स्वरूपलक्षणं
एतादृशं सः लक्षणं कदापि न स्वस्मिन् उपलभते, स्वस्मिन् न प्राप्नोति। जगतः सृष्टिकर्ता अहम् इति सः न पश्यति आत्मानम्। अग्रे गच्छतु जी प्रकाश जी। तर्हि जगतः सृष्टिकर्ता सः अन्यः, अहम् अन्यः इति पश्यति। तस्मात् सः वदति अहं न परमेश्वरः। भवदीय वाक्येन मम बोधो न जायते। एतत् स्वाभाविकमेव, वस्तुतः एवमेव। एतदर्थमेव अस्य वाक्यस्य यः विवक्षितः अर्थः, सः अर्थः वक्तव्यः, बोद्धव्यः भवति। तदर्थमेव शास्त्रकाराः प्रवर्तनं कुर्वन्ति। वेदान्ताः एतस्य महावाक्यस्य अर्थं बोधयितुं प्रवृत्ताः सन्ति। एतस्य अर्थस्य अवगमनाय नानाविधाः प्रक्रियाः अवलम्बिताः सन्ति। बिम्बवादः, अवच्छेदवादः इत्यादयः। यस्य अधिकारिणः यया प्रक्रियया एषः अर्थः अवबुद्धो भवेत् तथा सा प्रक्रिया उपकल्पिता भवति। बिम्बवादः, उदाहरणाय वयं बिम्बवादं स्वीकुर्मः, किञ्चित् स्वीकृत्य आलोचनां कुर्मः। मम पुरतः एकः दर्पणः वर्तते। तर्हि किं भवति? दर्पणे अहं मम मुखं पश्यामि। एतत्तु स्पष्टम्। मम एकं मुखं दृश्यते दर्पणे, तन्मुखं ममैव मुखम् अहं जानामि। मम पार्श्वस्थः अपरः अपि अस्ति, सः अपि इदं द्रष्टुं शक्नोति। सः दर्पणे मम एकं मुखं पश्येत्, दर्पणस्य सम्मुखेपि एकं मुखं पश्येत्। तर्हि तस्य दृष्ट्या मम मुखद्वयम् इति भासेत। दर्पणे एकं मुखं, बहिः एकं मुखम्। बहिः यद् मुखं भाति तत् ममैव मुखम्। दर्पणे यत् मुखं भाति तदपि ममैव मुखम्, परन्तु द्वेधा भाति। यदा तत्र द्वेधा भाति वयं तत्र भेदं कुर्मः। इदं बिम्बमुखम्, इदं प्रतिबिम्बमुखम् इति। दर्पणे भासमानं मुखं प्रतिबिम्बमुखम्, बहिः भासमानं मुखं बिम्बमुखम् इति। पार्श्वस्थः बिम्बः प्रतिबिम्बः इति विषयद्वयमपि अवगच्छति, अन्येपि द्रष्टुं शक्नुवन्ति। एकः दर्पणः यदा अस्ति तदा बिम्बः प्रतिबिम्बः इति एकस्य द्वौ भेदौ सम्पन्नौ। शास्त्रकाराः वदन्ति अत्र तृतीयोऽपि प्रकारः वर्तते इति। तृतीयः प्रकारः कः? दर्पणे यद् मुखं भवति तत् ममैव मुखम्, बहिः यद् मुखं भाति तदपि ममैव मुखम्। मम एकमेव मुखं, मुखद्वयं नास्ति। तर्हि दर्पणे भासमानं बहिः अवभासमानं च मुखं तु एकमेव। यदि एकमेव मुखं तर्हि तत् प्रतिबिम्बमुखम् उत बिम्बमुखम्? मया उच्यते तत् मुखम्, तन्न प्रतिबिम्बमुखं न वा बिम्बमुखम्। परन्तु इदं यन्मुखं वर्तते मम मुखं तदेव प्रतिबिम्बमुखमपि भवति, तदेव बिम्बमुखमपि भवति। दर्पणरूपम् उपाधिं स्वीकृत्य दर्पणे यदा भाति तदा तत् प्रतिबिम्बमुखम् इति नाम प्राप्नोति। यदा अस्य प्रतिबिम्बमुखम् इति नाम लब्धम्, अस्य पुरतः विद्यमानस्य मुखस्य बिम्बमुखम् इति नाम आगतम्। प्रतिबिम्बत्वम् अपेक्ष्य अस्य बिम्बत्वम्
न तु प्रतिबिंब अभावे तस्य बिंबत्वम्। यदा उपाधिः दर्पणः अपसारितः तदा एकं मुखमेव वर्तते। अनेन दृष्टान्तेन शास्त्रकारैः इदं बोधयितुम् इष्टं यत् वस्तुतया तत्त्वम् एकम्। उपाधिवशात् जीवः इति जीवात्मरूपेण, ईश्वरः इति ईश्वरात्मरूपेण च वर्तते। जीव ईशो विशुद्धा चित् इति चित् त्रैविध्यम् उच्यते। अत्र यथा वयं स्लैड् मध्ये पश्यामः, जीव ईश्वरयोः भेदः वा अभेदः वा, तर्हि बिंब प्रतिबिंब मुखं स्वीकृत्य दर्पणे दृश्यमानं बिंबमुखं प्रतिबिंबमुखं वा? दर्पणे दृश्यमानं प्रतिबिंबमुखमेव। बिंबमुखं तु दर्पणे न दृश्यते, बिंबमुखं बहिरेव अस्ति। बिंबमुख प्रतिबिंबमुखम् इति अनेन रूपेण भेदः एव, अभेदो नास्ति। परन्तु मुखम् इति यदा दृश्यते तदा एकमेव। अनेन रूपेण तेन रूपेण च वर्तते। एवं चिन्त्यमाने जीव ईश्वरयोः भेदः वा अभेदः वा इत्युक्ते बिंब प्रतिबिंब भावः। ईश्वरः बिंबः, जीवः प्रतिबिंबः इति वयं स्वीकुर्मः। तदा ईश्वर जीवयोः जीवरूपेण ईश्वररूपेण च भेदः एव। ईश्वरो जीवो न, जीवः ईश्वरो न। ब्रह्मसूत्रेषु बहुत्र अस्य वाक्यस्य प्रतिपाद्यः अर्थः ईश्वरः एव इति कल्पयितुम् अयं जीवो न अयम् ईश्वरः इति प्रतिपादितमस्ति। तादृशानि बहूनि सूत्राणि सन्ति, न तु शारीरः जीवः। अतः बिंब प्रतिबिंब भावेन स्वीक्रियमाणे अनयोः भेदः एव। तर्हि किमुच्यते? तत्त्वमसि जीव ब्रह्मैक्यं शास्त्रप्रतिपाद्यं सत्यम्। अतएव तत्र भवति जीव ईश्वर वाचक शब्दयोः जहदजहल् लक्षणया स्वरूपपरत्वम् अखण्डार्थः इति उच्यते। जहल् लक्षण अजहल् लक्षण जहदजहल् लक्षण इति लक्षण त्रैविध्यमस्ति। यथा वाचक वाक् लक्षण व्यंजना इति अस्ति, तत्र लक्षणायाः एतत् भेद त्रैविध्यं शास्त्रेषु प्रतिपादितमस्ति। अतः जहदजहल् लक्षणया, जहदजहल् लक्षणायाः उदाहरणं वदति। कस्मिंश्चित् चिन्तयतु, एक रेस्, अश्वानां रेस् मध्ये, रेस् कोर्स् मध्ये अश्वाः धावन्ति। तदा कः अश्वः प्रथमं धावन् अस्ति इति पृष्टवान्। तदा अपरः वदति श्वेतो धावति। इत्युक्ते श्वेतः कदापि वर्णः न धावति, श्वेतवर्णयुक्तः अश्वः धावति इति श्वेतत्वे जहत्, जहत् इत्युक्ते त्यागः, अश्वत्वे अजहल् लक्षणा इति जहद् अजहल् लक्षणया अधिक विवरणं न करोमि। स्वरूपपरत्वम् अखण्डार्थः उच्यते। अत्र किञ्चित् विव्रियते। जीवः ईश्वरः इति उभयरूपेण विद्यते एकमेव चैतन्यम्। एकः आत्मा उपाधिवशात् बहुधा दृश्यते। तदेव अस्य चित्रस्य अन्तिमं वाक्यम्। एषः आत्मा उपाधिवशात् बहुधा भासते। अतः तत् यत् उपाधि विनिर्मुक्तं चैतन्यं तदेव जीव ब्रह्म ऐक्य रूपेण व्यवह्रियते। वस्तुतः द्वयोः यदा ऐक्यम् इति उच्यते, जीव ब्रह्म ऐक्यं कदापि न संभवति। पदार्थद्वयं वस्तुद्वयं पृथक् यदा वर्तते, द्वयोः योजनं यदा क्रियते तदा मेलनं भवेत्, ऐक्यं न भवेत्। एकत्वम् इत्युक्ते कः अर्थः? एकस्य धर्मः भावः इति भाति। परन्तु उपनिषदि एकस्य भावः धर्मः अपि न विवक्षितः अस्ति। अत्र को मोहः, कः शोकः, एकत्वम् अनुपश्यतः इत्यादिषु एकत्वं न एकम् एव। प्रायेण उपनिषदि
भावप्रत्ययः यः उच्यते सः स्वार्थे अनेकत्र प्रयुज्यमानः दृश्यते। अणिमा सययेषोणिमा इति वेदवाक्यम्। अत्र सामान्यतया अणिमा इत्यस्य अर्थः भवति अणोर्भावः, किन्तु अणुः इत्येव अर्थः वर्णितः। विवक्षितः अर्थः अत्र अस्ति धर्मी, तद्धर्मयुक्तः। भूमा, परमात्मनः भूमा इति शब्दः प्रयुज्यते। बहुशब्दात् भावप्रत्यये निष्पद्यते एतत् रूपम्। बहुत्वं वैपुल्यम् इति शब्दार्थः। किन्तु विपुलं तादृशं वस्तु तत्र अपरिच्छिन्नं वस्तु तत्र ग्राह्यम्। अहं मन्दं मन्दं विषयप्रवेशं कुर्वन् अस्मि। भावयामि भवन्तः एतस्य पृष्ठतः आगच्छन्तः सन्ति इति अहं भावयामि। अतः यदि आरम्भे किञ्चित् मम कथनस्य अर्थः नावगम्यते तर्हि मन्दं मन्दं श्रूयताम्। किञ्चित् क्रमेण वयम् अस्य शास्त्रस्य अन्तः प्रवेशं कुर्मः। एवम् अत्र जीव ब्रह्म एकत्वम् इति नापेक्षितम्, एकम् अनुपश्यतः शोको मोहः न भवति इति पर्याप्तम्। अत्र सर्वत्रापि यः धर्मः विद्यते सः अस्माभिः त्यक्तव्यः। धर्मिमात्रं यदा स्वीक्रियते तद्वस्तुतया एकम्। जीव ब्रह्म ऐक्यं न, इदम् एकं वस्तु। एतद् यद् ज्ञानं वर्तते तदेव अस्य महावाक्यस्य अर्थः। यदत्र लिखितमस्ति जीव ब्रह्म ऐक्यं न, जीवः ब्रह्म च एकम्। तर्हि महावाक्येन प्रतिपाद्यः एष एव अर्थः अस्ति। एतदर्थमेव प्रस्थानत्रयमपि प्रवृत्तम् अस्ति। परन्तु वयम् इदानीं विचारयामः। तत्त्वमसि इत्यत्र तत्पदार्थस्य अर्थः ईश्वरः, जगत्स्रष्टा, पालयिता। तत् श्रुत्वा सः वदति अहम् ईश्वरो न भवामि, कारणं मयि स्रष्टृत्वं नास्ति। समीचीनं। परन्तु सः कथम् आत्मानम् ईश्वरात् भिन्नं वेद? कथं जानाति अहम् ईश्वरः न इति? तदा वयम् उपलभामहे आत्मनि ईश्वर गुणानाम् अभावात् सः स्वात्मनि तद् अभावं पश्यति। अहं न ईश्वरः, अहं संसारी अस्मि, मम सुख दुःखे स्तः, अहम् ईश्वरः न। सः ईश्वरः असंसारी वर्तते। किमर्थम् एतद् वक्तुम् उद्दिष्टम्? अस्माकं यत् भेददर्शनमस्ति तत् धर्मपुरस्कारेणैव भवति। धर्मं पुरस्कृत्यैव धर्मभेददर्शनमेव तत्। यदा धर्माः तिरोहिताः, धर्म तिरस्करणेन कोऽपि आत्मनः ईश्वराभेदं नैव उपलभते, न द्रष्टुं शक्नोति च। परन्तु कथं धर्माः तिरस्करणीयाः? किं विद्यमानः धर्मः अपनेतुं शक्यते? न शक्यते। मम पुरतः एकः घटः अस्ति, अपरः पटः च अस्ति। घटः पटः च एतद्वयं भिन्नं भिन्नम्। उभयोः अभेदः नास्ति, अहं जानामि। तर्हि अनयोः कुतः भेदः? घटस्य पटस्य च बहवः धर्माः भिन्नाः सन्ति। यदि तयोः धर्मान् विस्मरामि तर्हि घटपटयोः अभेदः भवेत्? नैव भवितुमर्हति। घटपटयोर्मास्तु, द्वौ घटावेव स्वीकरोतु। द्वयोः घटयोः भेदकं धर्मं यदि अपनयामि, चिन्तयतु, अयमपि घटः अयमपि घटः, किं तौ एकीभूतौ भवतः? भेदकधर्माः कामं न भासन्ताम्, किन्तु स्वरूपद्वयं घटस्य तिष्ठत्येव। एतादृशं जीव ब्रह्म ऐक्यम् अत्र न विवक्षितम्। यतः ईश्वरस्य ईश्वरत्वं निष्कासयतु, जीवस्य जीवत्वं निष्कासयतु, तर्हि अनयोः अभेदः इत्येतादृशम् ऐक्यम् अत्र न विवक्षितम्। अत्र
स्वामी विवेकानन्दस्य वचनमेकं स्मर्यते। सः वदति, कश्चन यदि उपरि आनेतव्यः तर्हि सः प्रयत्नेन उपरि आनेतव्यः। तस्य अर्थः उपरि विद्यमानः अधः आनेतव्यः, तौ द्वौ समानौ इति अर्थः न कल्पनीयः। ब्राह्मणत्वविषये सः वदति, ये अन्ये जनाः ते तत्तुल्यम् उपरि आगच्छेयुः, न तु सः अधः आनेतव्यः। अतः तयोः धर्मस्य अपलापनेन ऐक्यं कदापि न विवक्षितं। तादृशम् ऐक्यम् अत्र न विवक्षितं, किन्तु बिम्ब प्रतिबिम्बवादेन यत्र एकं वस्तु उपाधिभेदेन भिन्नं भवति, तदा तद् यद् एकं वस्तु तदेव अत्र एकं जीव ब्रह्म ऐक्यत्वेन विवक्षितम् अस्ति। एतदर्थमेव महावाक्यार्थ ज्ञानात् पूर्वं महावाक्य घटक पदानाम् अर्थज्ञानम् अपेक्ष्यते। पदानामपि शक्यार्थ ज्ञानम् अत्र लिखितमस्ति, लक्ष्यार्थ ज्ञानम् इति द्वयमपि अपेक्ष्यते, द्वयमपि अपेक्षितम्। शक्यार्थबोधकमेव भवति सामान्यतया पदं, किन्तु तात्पर्यवशात् तस्य लक्ष्यार्थः अवगन्तव्यः भवति। सेकेंडरी मीनिंग इति यदुच्यते, प्राइमरी मीनिंग परित्यज्य सर्वदा वेदान्तशास्त्रे लक्ष्यार्थग्रहणं करणीयम्। यदा लक्ष्यार्थः अवगम्यते तदा महावाक्यार्थः अखण्डः भवति। कथं लक्ष्यार्थः अवगन्तव्यः? अस्य पदस्य लक्ष्यार्थः कः इत्युक्ते लक्ष्यार्थोऽपि शास्त्रेणैव अवगन्तव्यः। शास्त्रं परित्यज्य उपायान्तरं नास्ति। वयम् अनुभवपरीक्षां कृत्वा शास्त्रप्रतिपादितस्य विषयस्य उपपत्तिं चिन्तयितुं शक्नुमः, किन्तु साक्षात् शास्त्रप्रतिपाद्यम् अर्थमेव शास्त्रनिरपेक्षतया वयं नावगन्तुं प्रभवामः। शास्त्रं प्रमुखम्। तदर्थमेव वयं शास्त्रपरिचयवर्गं कुर्मः। किमर्थं शास्त्रं ज्ञातव्यं? मम यदा अनुभवसिद्धं भवति तदा किमर्थं शास्त्रम् इत्युक्ते शास्त्रस्य आधारेण वयं चिन्तनं करिष्यामः। शास्त्रम् इदानीम् एतत् कथं बोधयति इति चिन्तयामः। एकमेव वस्तु उभयात्मना वर्तते इत्येतत् बोधनार्थं शास्त्रम् एकां प्रतिक्रियाम् आश्रयेत्। तदेवं करोति, यद्यत् प्रतिबन्धकं तत् सर्वादौ प्रथमतया विचारणीयं बोधनीयम्। अत्र लिखितमस्ति, यद्यत् वस्तु प्रतिबन्धकमस्ति तदपनीय पश्यतु शास्त्रम्। उदाहरणं, त्वं कः कञ्चित् पृच्छति चेत् सः वदेत् अहं मनुष्यः। इतोपि त्वं कः? सः स्वकीयं नाम वदेत्, पितुः नाम, अमुकस्य पुत्रः, एतद् उद्योगं करोमि इति वदेत्। अस्तु, एतत् सर्वं कस्य परिचयः? न आत्मनः परिचयः। स तु मन्यते आत्मनः परिचयः इति आरम्भे भवेत्। एवम् आत्मनः परिचयः क्रियतेपि, व्यवहारे तथा अस्ति, अस्माभिरपि तदैव क्रियते, किन्तु सः परिचयः अस्य शरीरस्य एव, न तु अस्य आत्मनः यावन्ति शरीराणि सर्वेषां शरीराणां न, केवलम् अस्य शरीरस्य पुरतः विद्यमानस्य परिचयः। त्वं कः इति पृष्टे किं बुद्धवान्? सः शरीरमेव त्वं पदार्थं मनुते। इदानीं तत् स्पष्टम्। शरीरं तु आत्मा न इति बोधितम्। शास्त्रेण एव तद् बोधनीयम् इति नास्ति, तद् बोधयितुम् अन्याः उपपत्तयः अपि सन्ति। एतदर्थं वेदान्तः एव अपेक्ष्यते इति न। शरीरम् आत्मा न इति अस्माकं युक्तयोऽपि सन्ति। शरीरात् भिन्नो भवाम्यहं, संसारी अस्मि, यतः पापं पुण्यं वा यत्कर्म मया कृतं तस्य फलम् अहम् अनुभवामि, एवञ्च भोक्ता भवामि। एवं शरीरात् आत्मनः विवेकः सरलः स्थूलशरीरात्, अत्र यथा लिखितं स्थूलशरीरात् भिन्न सरलं, परन्तु एतस्य अन्तः एकं सूक्ष्मशरीरम् इति वर्तते। तस्य विवेचनम् आत्मनः, तस्य विवेचनं न तथा सरलं। सूक्ष्मशरीरे अपि
अंतःकरणात् आत्मनः विवेचनम् अतीव दुष्करं भवति। यतः इन्द्रियेभ्यः आत्मानं भिन्नतया ज्ञातुं शक्नुमः। यतः दर्शनं चक्षुरिन्द्रियेण, स्पर्शनं त्वगिन्द्रियेण, द्रष्टा स्प्रष्टा च अहं तु एकः एव, इन्द्रियं भिन्नम्। एवम् अहम् इन्द्रियेण पश्यामि, न तु अहमेव इन्द्रियम् इति अहं जानामि। अतः इन्द्रियापेक्षया आत्मनः भेदं सर्वोऽपि अवगन्तुं शक्नोति, प्रभवति, परन्तु अंतःकरणापेक्षया भेदं नावगच्छति। अहम् इच्छामि, अहं जानामि, अहं बिभेमि इत्यादि अनुभवः आत्मधर्मत्वम् अवगाहमानाः कथम् उपपद्यन्ते? यथा एषा पंक्तिः वेदांत परिभाषा इति धर्मराज अध्वरिणा लिखिते एक वेदांत पुस्तके विद्यमाना काचित् चर्चा। तत्र एषः प्रश्नः क्रियते नैयायिकेन। नैयायिकः पृच्छति, कामादयः अंतःकरण धर्माः इति यदि उच्यन्ते तर्हि अहम् इच्छामि, अहं जानामि, अहं बिभेमि इत्यादयः अनुभवाः कथम् उपपद्यन्ते? अहम् इच्छामि इति कथं भवति? कथं न भवति? उच्यते आत्मधर्मत्वम् अवगाहमानाः। अहम् इति आत्मा उच्यते, अहम् इच्छामि इत्युक्ते आत्मनि एव खलु वर्तते, कथं मनसि इति उच्यते? तर्हि समाधानं किम्? उच्यते अयः पिण्डस्य दग्धृत्वाभावेऽपि दग्धृत्वाश्रयवन्नितादात्म्य अध्यासात्। अत्र द्रष्टुं शक्नुमः। किञ्चित् वेगः अस्ति चेत् मन्दं करोमि, मन्दं मन्दम् अवगच्छामः। इतोपि 6 दिनानि सन्ति, अवगन्तुं शक्नुमः इति अहं भावयामि। तथा कठिनं न, अतः मन्दं मन्दमेव अहं वदामि। यथा अयो दहति इति व्यवहारः, तथा सुखाद्याकारक परिणाम्य अंतःकरण ऐक्य अध्यासात् अहं सुखी अहं दुःखी इत्यादि व्यवहारो जायते। समाधानं किम्? समाधानं भवतः भ्रमः एव अस्ति। अहम् इच्छामि इति उच्यताम्, किन्तु अनेन अनुभवेन मया कामसङ्कल्पादीनां विकाराणाम् आत्मवर्तित्वं गृह्यते इत्युच्यते चेत् भवतां भ्रमः एव। तथा अनुभवेन सनिष्कर्षं प्रतीयते। अहम् इति कथनमात्रेण आत्मा एव तत्र अनुभव विषयः इति कथञ्चिदपि निर्णेतुं शक्यते। यतोहि अहम् इति शरीरमपि उच्यते, अहम् इति शब्देन इन्द्रियस्यापि व्यवह्रियमाणत्वात्, क्वचित् मनसः व्यवह्रियमाणत्वात् अस्माकं रीत्या मनोविषयकः एव व्यवहारः। अहम् इच्छामि इति मनोधर्मः खलु, मयि प्रतीयते। तस्मात् अहं पश्यामि, अहं जानामि, अहं बिभेमि इत्यादि अनुभवमात्रेण एतत् सर्वम् आत्मनि एव एते गुणाः वर्तन्ते इति वयं निर्णेतुं न शक्नुमः। तत्र एकं दृष्टान्तं दर्शयति। एतादृशाः व्यवहारास्तु भ्रान्तिवशात् भ्रमात्मकाः इति समाधानम्। अत्र चित्रे वयम् एकं द्रष्टुं शक्नुमः। अयः पिण्डः दृश्यते, लोहपिण्डः, तस्य दग्धृत्व अभावेऽपि दग्धृत्वाश्रयवन्य तादात्म्य अध्यासात् यथा अयो दहति इति व्यवहारः। अयो दहति इति लोके व्यवहारः अस्ति। अयः नाम अयः पिण्डः, लोहविशेषः। तस्य दाह क्रिया स्वभावत्वं नास्ति। कदापि अयः न दहति। दाहकत्वं कस्य धर्मः? वह्नेर्धर्मः। यद्येवं तर्हि अयो दहति इति कथं व्यवहारः लोके? अयः पिण्डः मया अकस्मात् स्पृष्टः, अङ्गुली दग्धा, कथम् अयो दहति? मा स्पृश। अयः कथं वो दहति? वह्निः खलु दहति। सत्यं, वह्निरेव। कथं तर्हि अयो दहति इति प्रयुज्यते? दग्धृत्वाश्रय वह्नितादात्म्य अध्यासात्। वस्तुतः दग्धृत्व आश्रयः यः वह्निः, सः वह्निः अयः पिण्डे तादात्म्येन अध्यस्तः।
तप्तः अयः पिण्डः। तर्हि वह्नि अन्यः अयः पिण्डः अन्यः इति अस्माकं प्रतीतिः अस्मिन् सन्दर्भे नास्ति। प्रतीतिरस्ति चेत् तत्र वह्नि पृथक् दृश्येत वा? न दृश्यते, अयः पिण्ड एव दृश्यते। यदा स्पृष्टं तदा ज्ञातं दहनं। यदा विवेको नास्ति अयः पिण्डः अन्यः अयः पिण्डात् भिन्नः वह्निर्न दृश्यते इत्यस्य कोऽर्थः? तत्र तादात्म्येन अध्यस्तः इति अर्थः। एवञ्च यद्यपि अयः पिण्डे दाहकत्वं, दग्धत्वम् इत्युक्ते दाहकत्वं नास्ति, दग्धत्वस्य वह्नेः धर्मेऽपि तादृश दग्धत्वाश्रय वह्निः यदा अयः पिण्डे तादात्म्येन अध्यस्तो भवति तर्हि अयो दहति इति व्यवहारः उपपादयितुं शक्यते इति किल लोकाद् अवगम्यते। तद्वदेव तर्हि कथं वक्तव्यं? यद्यपि आत्मनि कामादयः न सन्ति किन्तु अंतःकरणे एव सन्ति, तथापि तादृशं कामाद्याश्रयं यद् अंतःकरणं तदन्तःकरणम् आत्मनि तादात्म्येन अध्यस्तम् इति यदि उपपादयितुं शक्यते तर्हि अहम् इच्छामि इति कामादेः आत्मधर्मत्वम् अवगाहमानाः अनुभवाः उपपादयितुं शक्याः इति वेदान्त परिभाषा ग्रन्थस्य ग्रन्थकारस्य आशयः। कश्चन भागः एव स्वीक्रियते। दग्धत्वाश्रयस्य वह्नेः अयः पिण्डे तादात्म्य अध्यासः अपेक्ष्यते, तद्वत् कामाद्याश्रयस्य अंतःकरणस्य आत्मनि तादात्म्य अध्यासः अपेक्ष्यते। तावदेव। तद्भवति वा? तद्भवति इत्युपपादयितुं वयम् इच्छामः। आत्मनि अंतःकरणम् आरोप्यते इति भवति वा? भवति इत्युपपादयिष्यामः। आत्मा तु शुद्धः, तत्र अंतःकरणादिकम् आरोपणीयम्। पश्यतु, सुषुप्तौ आत्मा स्वरूपेण प्रकाशते। सुषुप्ति इत्युक्ते निद्रा, अवस्थात्रयम् इति वयं सर्वे पूर्ववर्गेषु अपि पठितवन्तः। जाग्रत्, स्वप्न, सुषुप्ति। तत्र आत्मा प्रकाशते। प्रकाशते वा न वा? वयं न जानीमः। प्रकाशते इत्येव वक्तव्यं। कथं वक्तव्यं? श्रुतिबलात् वक्तव्यं। केवलेन तर्केण किमपि न कल्पयामः, श्रुतिबलात् कल्पयामः। श्रुति किं वदति? आत्मा स्वप्रकाशः इति वदति। नित्यज्ञानस्वरूपः इति वदति। नित्यज्ञानस्वरूपः आत्मा कस्याञ्चित् अवस्थायां न प्रकाशते इति भवति वा? एवं वक्तुं शक्यते वा? न शक्यते। तस्य नित्यज्ञानस्वभावत्वं तर्हि न स्यात्। तथा च नित्यज्ञानस्वभावस्य आत्मनः प्रकाशः सुषुप्तावप्यस्ति इत्येतावता निर्णयः स्वीक्रियते। तर्हि तदुपरि आलोचनीयं। यदि सुषुप्ति दशायाम् आत्मा प्रकाशते तर्हि अहम् इति किमर्थं न अनुभूयते सुषुप्तौ? उत्तमः प्रश्नः खलु। अहम् इति प्रतीतिः अस्ति वा सुषुप्तौ? अस्ति वा? नास्ति। जाग्रत् काले अस्ति वा? अस्ति। स्वप्नकाले अस्ति वा? अस्ति। सुषुप्ति काले नास्ति। आत्मस्वरूप प्रकाशस्य जाग्रत् स्वप्न सुषुप्तिषु तिसृषु अपि अवस्थासु समानत्वेपि अविशेषेपि सुषुप्तौ किमर्थम् अहम् इत्यनुभवो नास्ति? तत्र एकं कारणम् उभाभ्यामपि चिन्तयितुं शक्यते। सुषुप्ति दशायां मनो निवृत्तम्। मनः इत्ययं पदार्थः अस्ति खलु, तत् निवृत्तम्। निवृत्तव्यापारं मनः इति वदति। निवृत्तव्यापारं मनः। तत्र नैयायिकाः अपि तद् अङ्गीकुर्वन्ति। पुरीतन्नाडीं प्रविश्य तत् मनः लयं प्राप्नोति, अतः वयं निद्रां कुर्मः। काचित् नाडी शरीरे अस्ति, पुरीतत् इति नाडी, तां नाडीं प्रविशति मनः इति नैयायिका अपि अङ्गीकुर्वन्ति। तत्र व्यापार उपरमः अस्ति इति ज्ञायते। तर्हि मनः यदा स्वकीयं व्यापारं प्रारभते तदा उत्थितस्य जनस्य अहम् इति बोधो जायते। प्रथमक्षणे जायते। यदा मनः उपरतं तदा नास्ति। एवञ्च मनोव्यापार तदभावाभ्यामेव अहमित्यानुभवः तदभावश्च भवति।
इत्यनया परीक्षया वयम् अवगन्तुं शक्नुमः। किञ्चित् मन्दं मन्दं मम पृष्ठतः आगच्छन्ति चेत् अवगन्तुं शक्नुवन्ति। तथा च अहम् इति उल्लेखपूर्वः अनुभवः मनसः सत्त्वे एव इति निश्चितम्। अहम् इच्छामि, अहं जानामि, अहं बिभेमि इत्याद्यनुभवाः अपि तदा एव भवन्ति। एते धर्म सर्वे मानसाः। तस्मात् मनस्सम्बन्धे सति एतत् सर्वं वर्तते, मनस्सम्बन्ध अभावे एतत् सर्वं नास्ति इति लोकानुभवः अस्माकं। किञ्चित् परीक्षापूर्वकः अयम् अनुभवः। सुषुप्तौ मनस्सम्बन्धः नास्ति इत्येवमेव अनुभोक्तुं वयं न शक्नुमः। किञ्चित् परीक्षया ज्ञातुं शक्यते। श्रुतिं विनैव अवगन्तुं शक्यते। मनः इति किञ्चित् कल्पितं चेत् तदित्थमेव कल्पनीयं भवति। सुषुप्तिदशायां निर्व्यापारम्, अन्यदशाद्वये सव्यापारम् इति सर्वैरपि तथैव कल्प्यते। तथा च मनस्सम्बन्धे सति अहम् इच्छामि, अहं जानामि, अहं बिभेमि इत्यादयः अनुभवाः जायन्ते। मनसः निर्व्यापारता दशायाम् इमे अनुभवाः न सन्ति। तस्मात् मनः किञ्चित् तत्र कार्यं करोति इति स्पष्टम्। तत् किं कार्यं मनसः इति जिज्ञासायां श्रुतिः वदति, एते सर्वे धर्माः मानसाः, ते आत्मनि भासन्ते। आत्मनि एते धर्माः सन्ति इति स्वीक्रियताम् इत्युक्तौ आत्मनि यदि भासेरन् तर्हि सुषुप्तौ किमर्थं न दृश्यन्ते? यदि इमे सर्वे विकाराः आत्मनः स्वरूपे अन्तर्गताः स्युः तर्हि आत्मस्वरूपे प्रकाशमाने किमर्थं न प्रकाशन्ते इति वक्तव्यम्। तदा नैयायिकः किं वदेत्? सुषुप्तिदशायाम् आत्मस्वरूपमेव न प्रकाशते भो इति वदेत्। तत्तु तथा स्वीकर्तुं न शक्यते, कारणं श्रुतिविरोधः। तस्मात् श्रुत्यर्थम् अनुसन्धाय सिद्धान्तः सर्वदा वक्तव्यः। श्रुतिविरुद्धः सिद्धान्तः न कदापि वक्तव्यः। अतः आत्मस्वरूपं सुषुप्तौ अपि प्रकाशते इत्येव वक्तव्यं। तर्हि कामादयस्तु प्रकाशन्ते वा न वा? अत एव ज्ञायते ते सर्वे आत्मनो धर्माः न। श्रुतिश्च तदेव वदति, इमेन आत्मनो धर्माः असङ्गो ह्ययं पुरुषः इति श्रुति वदति। आत्मनः सङ्ग एव नास्ति, इमे सर्वे अन्तःकरणस्य इति वदति च। तादृशकामादियुक्तं यद् अन्तःकरणं तस्य अत्र तादात्म्येन अध्यासो जातः। तद्वशादेव अहम् इच्छामि, अहं जानामि इत्यादयः प्रतीतयो जाताः। एतावता एते सर्वे आत्मनो धर्माः इति न वक्तव्यम् इति वेदान्तवाक्यानामपि तात्पर्यं परीक्ष्य वयं निर्णयामः। अत्र कश्चिदपि अंशः अवगन्तव्यः। तादात्म्येन अध्यासः इति किमर्थं वक्तव्यम्? दृष्टान्ते पश्यतु। तादात्म्येन अध्यासः इत्यत्र कथम् उपपादितम्? अयसः अपेक्षया वह्निः अतिरिक्तः न दृश्यते। अयसि वह्निसंयोगः वर्तते इति अस्माकम् अनुभवः अस्ति वा? नास्ति। यदा वह्निर्ज्वलति तदा उच्यतां वह्निसंयोगः अस्ति इति, तथा नानुभूयते। अयः एव मां दहति इत्येव अस्ति अस्माकम् अनुभवः। जानन्नपि वदति अयसः दग्धृत्वं नास्ति इति जानन्नपि तथैव अनुभवति। स्वरस अनुभवः तथैव अस्ति। यस्मात् विविच्य न अनुभूयते तद् तत्र तादात्म्येन वर्तते इत्येव वक्तव्यम्। तादात्म्येन वस्तुगत्या अस्ति इति वक्तुं न शक्यते। तादात्म्यस्य वस्तुगतत्वं नास्ति। अयसश्च वह्नेश्च वस्तुगत्या तादात्म्यम् अस्ति वा? वह्निः अन्यः पदार्थः, अयः अन्यः पदार्थः। अनयोः वास्तविक तादात्म्यं नास्ति चेदपि तादात्म्यं यद् अनुभूयते तर्हि का गतिः इत्युक्ते आरोपः इत्येव वक्तव्यम्। तादात्म्येन आरोपः। यद्येवम् अत्रापि तथैव उच्यताम्। आत्मा शुद्धः, आत्मनि अन्ये कलङ्काः न सन्ति, मनस्तु सविकारम् इत्यस्माकम् अनुभवः अस्ति वा? अहं विकारवान्
अत्र लिखितमस्ति प्रथमं अहं विकारवान् इत्येव वयम् अनुभवामः, अहम् इच्छामि इत्येतावान् एव अनुभवः। तत्र भागद्वयमस्ति, आत्मा अन्तःकरणम्। अहम् इच्छामि इत्येतत् आत्मनि वा अन्तःकरणे वा, कामादयस्तु अन्तःकरणे एव सन्ति इति अनुभूयते वा न, अहम् अनुभवामि इति एकमेव वयं वदामः। तादृशं तादात्म्यं मनसः आत्मनि आरोपितं। तर्हि मनः इत्यस्य पदार्थस्य आत्मस्वरूपत्वात् पृथक् अप्रतीयमानत्वाच्च इदं निर्णीयते यत् मनः इत्ययं पदार्थः आत्मतादात्म्यं प्राप्तः। वास्तविकं तादात्म्यं भवति वा न भवति, तस्मात् वयं वदामः एतद् अध्यस्तमस्ति। केन सम्बन्धेन? तादात्म्येन अध्यस्तम्, तस्मात् तादात्मकमेव प्रतीयते इति यथा प्रतीति अत्र आरोपः कल्पनीयः इति वेदान्तपरिभाषा। केवलं शास्त्र वेदान्तशास्त्र विचाररीतिः कथं गच्छति इति अवगन्तुम् अद्य एतादृश एकः लघुः शास्त्रस्य परिचयः, एतादृश ग्रन्थकार द्वारा शास्त्रपरिचयः कारितः। तदर्थं श्रुतिः वदति अवस्थात्रयस्य विवेचनं भवान् प्रथमं करोतु इति तत्र अवतारयति। जाग्रत् स्वप्न सुषुप्ति इति अवस्थाः। अवस्थात्रयम् अस्माकं सर्वेषामपि अस्ति इति सर्वोऽपि जानाति, परन्तु अवस्थात्रयं स्वीकृत्य आत्मनः स्वरूपं न विचारयति जनः, तदेव समस्या। जाग्रदवस्थायां यथा अहम् आत्मानं भावयामि तदपेक्षया किञ्चित् वैलक्षण्यं स्वप्नावस्थायां दृश्यते, ततोपि वैलक्षण्यं सुषुप्त्यवस्थायां दृश्यते। किञ्चित् विवेचयामि, अत्र 5 निमेषमपि अद्य स्वीकृत्य अत्र अहं स्थगयामि। जाग्रदवस्थायां महान् भेदः, अहम् अन्यः सः अन्यः, अत्यन्तमस्ति वैलक्षण्यं। स्वप्नावस्थायाम् इदानीम् एतत् पुस्तकम् इत्यादि अहं यथा पश्यामि तथा अपरः अपि पश्यति। स्वप्ने कः भेदः? अहमेव पश्यामि, अहम् एकः एव द्रष्टा, अन्यः न द्रष्टा। किन्तु अहं भेदं पश्यामि आत्मनः अन्येषाञ्च। केवलम् अहमेव स्वप्नं पश्यामि, अन्ये न पश्यन्ति। मम स्वप्नं, मदीय स्वप्नस्य द्रष्टा अहमेव। तत्र अहम् आत्मानमपि पश्यामि, अन्यान्श्च पश्यामि। इदमस्ति जाग्रदपेक्षया स्वप्नस्य वैलक्षण्यं। ततोपि अग्रे सुषुप्तिं विचारयामः। तत्र अहम् इत्येव आत्मानम् अहं न भावयामि, तत्र न कोऽपि भेदः दृश्यते, किमपि न दृश्यते, न वा अन्येन दृश्यते सुषुप्तौ। यदि अहं चैतन्यरूपः, अहम् इत्यत् स्वरूपं चैतन्यरूपम्, अहम् अस्मि वा न वा इत्यत्र अन्यत् किमपि प्रमाणं नापेक्षितम्। अहम् अस्मि वा इति एतद् बोधयितुम् अन्यत् प्रमाणं, प्रत्यक्षप्रमाणम्, अनुमानप्रमाणम्, उपमानप्रमाणं किमपि नापेक्षितं। यतः अहं चैतन्यरूपः स्वप्रकाशः, तदा सुषुप्त्यवस्थायां वा जाग्रदवस्थायां वा स्वप्नावस्थायां वा कं विशेषं पश्यामि इति चिन्तनीयम्। इदम् अस्माभिः उपलब्धुं शक्यते। जाग्रति स्वप्ने वा यः भेदः लभ्यते सः एकोऽपि भेदः सुषुप्तौ न लभ्यते, किन्तु एकं लभ्यते, तस्य नाम आनन्दः। तदेव तैत्तिरीयोपनिषदपि वदति। उपनिषदाम् अध्ययनमपि वयं करिष्यामः, वेदान्त रसं वयम् आस्वादयितुं शक्नुमः। आनन्दो ब्रह्मेति व्यजानात्, तत्र विद्यमानस्य स्वरूपस्य वर्णनं श्रुतिः करोति। अस्माभिः तद् अङ्गीकरणीयमेव। तत् स्वरूपं किं? तम् आनन्दं वयम् अनुभवामः। इदमेव अस्माकं वास्तवं स्वरूपम् इति तेन अस्माभिः अवगन्तव्यं। यतः अन्य सम्बन्धात् यद् रूपम् आगच्छति तद् वास्तविकतया अस्माकं स्वरूपं न। शरीर सम्बन्धात् अहं मनुष्यो भवामि, तर्हि एतद् मदीयं रूपं न, अहं न मनुष्यः। अंतःकरण सम्बन्धात् अहं स्वप्नं पश्यामि, तर्हि सः स्वप्नः अपि अपगच्छति। तर्हि सुषुप्ति काले कस्य सम्बन्धात् मया आनन्दः अनुभूयते?
न कस्यापि सम्बन्धात् नाहं तत्र किञ्चित् पश्यामि, नाहं खादामि, नाहं स्पृशामि, नाहं रुचिं जानामि, नाहं किमपि व्यापारं कृत्वा आनन्दम् अनुभवामि, किन्तु उत्थितः जनः सुखमहम् अस्वाप्सम् इत्यपि वदति। सः स्वकीयः आनन्दः तदानीं प्रकाशते। सुषुप्ति दृष्टान्तः श्रुतौ उपन्यस्यते। पश्यतु, भवतः आत्मनः स्वरूपं कीदृशं वर्तते इति। भवान् आत्मानम् अन्यथा मत्वा महावाक्यात् जायमानस्य बोधस्य अनङ्गीकारं करोति भो, परन्तु इदानीं तादृशः यः अनुभवः सः समीचीनो वा न समीचीनः, इदमेव भवतः सर्वदा विद्यमानं स्वरूपं सुषुप्त्यवस्थातः मोक्षावस्थायाः कियान् विशेषः इत्युक्ते सुषुप्तौ अज्ञानम् अपि अस्ति। यतः उत्थितस्य जनस्य वाक्यं न किञ्चिदवेदिशं सुखमहमस्वाप्सम्, मोक्षावस्थायां तन्नास्ति इत्येतावानेव तत्र भेदः, नान्यः कोऽपि। तदेव वास्तविकतया सच्चिदानंद स्वरूपं। तादृशं स्वरूपं बोधयितुं वेदांत शास्त्रं प्रवृत्तम्। अस्माकं पूर्वजैः ऋषिभिः एषा वेदांत परंपरा आरब्धा। मनुष्यस्य वास्तविकं यत् आनंद स्वरूपमस्ति तं स्वरूपं सः कथं विस्मरेत्। शृण्वन्तु विश्वे अमृतस्य पुत्राः इति श्रुतिः आहूय अस्मान् सर्वान् बोधयति। हे भवन्तः एतत् स्वरूपं जानन्तु, तत् स्वरूपं ज्ञातुं वयम् अग्रिमेषु दिनेषु अस्माकं शास्त्रगङ्गायां श्रुतिगङ्गायाम् अवगाहनं कृत्वा एतस्य रसम् अनुभवामः। अद्य अत्र वयं समयाभावात् स्थगयामः। श्वः चतुर्वादने पुनरपि एतादृश विचारं कर्तुं वयं प्रयत्नं कुर्मः। अद्य इतोपि विषयाः सन्ति, किन्तु समयाभावात् अत्र स्थगयामः।